अहम प्रतापचंद्र षडंगी लोकसभायाः सदस्यत्वेन निर्वाचितः निश्चयेन परमेश्वरस्य नामना सपे यदहं विधिना स्थापितं भारतस्य संविधानं प्रति सत्यां श्रद्धां निष्ठा च धारयिष्ये यदहं भारतस्य संपूर्ण प्रभुत्व संपन्नतां अखंडतां च रक्षिष्यामि तथा यत्पदं ग्रहीतुम् अहम् उद्युतोऽस्मि तस्य कर्तव्यानि श्रद्धापूर्वकं निर्वक्ष्यामि। प्रतापचंद्र षडंगी। अहम् प्रतापचंद्र षडंगी लोकसभायाः सदस्यत्वेन निर्वाचितः निश्चयेन परमेश्वरस्य नामना सपे यदहं विधिना स्थापितं भारतस्य संविधानं प्रति सत्यां श्रद्धां निष्ठा च धारयिष्ये यदहं भारतस्य संपूर्ण प्रभुत्व संपन्नतां अखंडतां च रक्षिष्यामि तथा यत्पदं ग्रहीतुम् अहम् उद्युतोऽस्मि तस्य कर्तव्यानि श्रद्धापूर्वकं निर्वक्ष्यामि।